अत्रितनय गुरुदत्तनिगे चित्रचरितगुरुमूर्तिगे धात्र्यतिरुभुत भक्तःरसलुव स्तोत्रप्रिय दत्तात्रेयगे मङ्गळं जय मंगलं गुणात्मक मूरु जगति संचारिपगे धारुण्युरिता हस वरिजमित्र प्रकाशनगे मङ्गलं जय मङ्गलम् कलियुगलि कलिहरणे जलजभवार्चित चरणनगे खलसंहर तिलियलो त्रिगुणातीतनगे मङ्गलं जय मङ्गलं वाडि क्षेत्रनिवासे रूढियरजके कोट्टवगे सि वेदव पतितनमुखदिूढव जनगे तोरगे मङ्गलं जय मङ्गलं बरडेमय हिण्डे कोरडु सतिरलद चिगिसिदगे शरणतन्तु तन्तु कनग श्रीशैलव बहु त्वरितदि तोसि मेरे मङ्गलं जय मङ्गलम् कुष्ठव हसद महिमनगे इष्टार्थवीय गुर्वीगे अष्टस्थान अष्टरूपदि इष्टार्थावतानि मङ्गलं जय औदुम्बरछाया औदुम्बरछायाप्रिये वेदके तदलीलनगे नी मेदिनिगन्धर्वानगर मोद लीलय तोरिदगे मङ्गलं जय मङ्गलम् बे पुत्रे कञ्जनाभसेवित पदगे भञ्जि दैत्यरशिष्टर सल्व मञ्जुळपे मङ्गलं जय मङ्गलम् यति नरसिंहसरस्वतीगे यतिवर श्रीपादश्रीवल्लभरिङ्गतिमुददिन्दल मङ्गलवेनुवे मङ्गलं जय मङ्गलम् कृष्णानदितटवासनि ये सेवितये विष्णुशिष्यना मन्निसि मन्सि सर्वे मङ्गलं जय मङ्गलम् आदिमध्यन्तरहितनिगे साधुस्वरूपदितोरुवगे, ेमदि भक् सल मङ्गलं जय मङ्गलम् श्रीगुरुमहि तोरगे जगदोद्धारा दीक्षापतिगे अगडिया वासगे नर नारायण भगवान् गुर्वीगे मङ्गलं जय मङ्गलं मङ्गलं जय मङ्गलं मङ्गलं जय मङ्गलं